सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। चतुर्थः श्लोकः। अस्फुटे वपुषि ते प्रयत्नतो धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रतामुद्वहेम भवदङ्घ्रिचिन्तकाः। पदच्छेदः। अस्फुटे वपुषि ते प्रयत्नतः धारयेम धिषणां मुहुः तेन भक्तिरसम् अन्तः आर्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः। अन्वयः। वयं ते अस्फुटे वपुषि प्रयत्नतः धिषणां मुहुः धारयेम भवदङ्घ्रिचिन्तकाः तेन भक्तिरसम् अन्तः आर्द्रतां च उद्वहेम। तृतीये श्लोके प्राणायाम प्रत्याहारो अंगे उक्तवान्। प्रत्याहारानन्तरं धारणां वर्णयति। अष्टौ योगाङ्गानि पुनः स्मरामः। यमनियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः। एषु यमः नियमः आसनं प्राणायामः प्रत्याहारः एतानि योगस्य पञ्च बहिरङ्गानि सन्ति। अन्तरङ्गत्रयं धारणा ध्यानं समाधिः उच्यते। योगशास्त्रग्रन्थेषु योगः यमनियमासनाभ्यां प्राप्तबीजः भवति। आसन प्राणायामाभ्याम् अंकुरितः भवति। प्रत्याहारेण कुसुमितः भवति। एतत् पञ्चकं बहिरङ्गम्। धारणादित्रयेण फलति। इदम् अन्तरङ्गसाधनम्। चतुर्थेन श्लोकेन धारणा इति योगाङ्गं वर्णयति। प्रत्याहारस्य अनन्तरं धारणां करिष्यामः इत्याह। वयं ते अस्फुटे वपुषि प्रयत्नतः धिषणां मुहुः धारयेम। वयम् एवं प्रत्याहारावस्थां प्रपन्नाः प्राप्ताः वयं ते तव भगवतः विष्णोः वपुषि दिव्यविग्रहे। कीदृशे वपुषि? अस्फुटे वपुषि। अस्फुटे न स्फुटम् अस्फुटं तस्मिन् अस्पष्टे अव्यक्ते स्वरूपे। स्फुटम् इत्युक्तौ चक्षुषा साक्षात्कृतत्वेन स्पष्टं प्रतीयमानम् इति। सम्यक् द्रष्टुं शक्यते इति। तन्न भवति इति अस्फुटम्। आरम्भे भगवतः स्फुटं रूपं मनसि न प्रकाशते। केवलं श्रुतत्वेन आपाततः प्रतीयमानमित्यर्थः। सरलतया वदामि, भगवान् एतादृशः एवं विधः इति कविः श्रुतवान् एव। साक्षात् भगवद्दर्शनं न अभवत् खलु। अतः भगवद्रूपं मनसि स्पष्टरूपेण न स्फुरति। चाक्षुष साक्षात्कार अभावेन स्फुटप्रतीतिरहिते वपुषि तथाविधे वपुषि भक्तानुग्रहाय अंगीकृत
लीलाविग्रहे रमणीयविग्रहे सजल जलधरश्यामले रूपे वपुस् शब्दः सप्तम्याम् एकवचने वपुषि वपुषि वपुषोः वपुषु अथवा वपुषु तथाविधे ते अस्फुटे वपुषि तव अव्यक्तस्वरूपे धिषणां धारयेम बुद्धिं स्थापयेम कथं प्रयत्नतः प्रयत्नं कृत्वा अवधानेन मनसि तत्तदवयव स्फुरणार्थम् अवधानेन यत्नेन केशादिपादं भगवद्रूपं मनसि स्पष्टं निधाय विचिन्त्य बुद्धेः निद्रादिदोषे सति कदाचित् निद्रा बाधा भवति अतः तत् उद्बोधने यः प्रयासः तथा बुद्धेः अन्यविषयालम्बने सति तच्छमनं कर्तव्यमिति यः प्रयासः सः प्रयत्नः इति अवगच्छामः। प्रयत्नतः प्रयत्नतः धिषणां बुद्धिं बुद्धिर्मनीषा धिषणा धीः प्रज्ञा सेमुषी मतिः इति अमरकोशे बुद्धेः पर्यायपदानि। प्रयत्नेन वयम् अस्माकं बुद्धिं तव अस्फुटे वपुषि मुहुर्मुहुर् पुनः पुनः किमर्थं पुनः पुनः इति उच्यते अभ्यासकाले मध्ये मध्ये प्रतिबन्धाः भवेयुः तान् प्रतिबन्धान् पराजेतुम् अभ्यासयत्नं सूचयति मुहुर्मुहुः इत्यनेन। शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्येत आत्मन्येव वशं नयेत्। चञ्चलं मनः शब्दादिषु विषयेषु यत्र यत्र प्रवर्तते ततः ततः तत् प्रतिनिवर्तयेत् आत्मन्येव वशं नयेत् आत्मनि एव तत् प्रवृत्तयेत् इति भगवद्गीतायां। मुहुर्मुहुः धिषणां धारयेम कुत्र अस्फुटे वपुषि धारयेम सम्यक् स्थापयिष्यामः धिषणां मुहुर्मुहुः ते वपुषि धारयेम। धृ धातोः निच् धारि इति भवति तस्मात् ण्यन्तात् अथवा निजन्तात् धारेः विधिलिङि परस्मैपदे उत्तमपुरुषबहुवचनं रूपम् धारयेयं धारयेव धारयेम एवं धारणां कलयामः इति। विजातीयज्ञानप्रवेशेन निद्रादोषादिना वा धारणा प्रतिबन्धः जायते तथापि वयं विरताः न भविष्यामः पुनः पुनः प्रयत्नं कृत्वा धिषणां भगवतः वपुषि धारयेम। श्रीमद्भागवते द्वितीये स्कन्धे प्रथमे अध्याये श्रीशुकमहर्षिः उपदिशति। श्रीशुक उवाच जितासनो जितश्वासो जितसङ्गो जितेन्द्रियः स्थूले भगवतो रूपे मनः सन्धारयेत् धिया। भगवतः स्थूले रूपे मनः धिया बुद्ध्या सम्यक् धारयेत् इति। अनन्तरं रूपवर्णनमस्ति। आदौ विराट् स्वरूपवर्णनमस्ति श्रीमद्भागवते। भगवतः स्थूलरूपे कथम् इदं समग्रं विश्वं दृश्यते इति उच्यते। तत् समाप्य प्रसन्नवक्त्रं
नलिनायते क्षणं कदम्बकिञ्जल्कपिशङ्गवाससम् इत्यारभ्य अङ्गप्रत्यङ्गवर्णनम्। ईक्षेत चिन्तामयम् एनमीश्वरं यावन्मनो धारणया अवतिष्ठते इत्यत्र समाप्यते। मनः धारणया यावत् अवतिष्ठते तावत् एवं विधं वर्णितं। चिन्तामयम् एनम् ईश्वरम् ईक्षेत, ईश्वरं भावयेत् इत्यर्थः। नारायणीये केवलं भगवतः लीलाविग्रहस्य सूचना एव अस्ति। भगवतः विराट् रूपवर्णनम् अत्र नास्ति, तत् षष्ठे दशके कृतमस्ति। अस्तु, पातञ्जलयोगसूत्रे विभूतिपादस्य प्रथमं सूत्रं देशबन्धश्चित्तस्य धारणा इति। चित्तस्य देशबन्धः धारणा। यत्र नाभिचक्रादौ देशे, नाभिचक्रे वा हृत्पुण्डरीकादिदेशे वा नासाग्रे वा, तस्मिन् देशे चित्तस्य बन्धः, चित्तस्य स्थिरीकरणं, स्थापनं, एकाग्रत्वं धारणा इत्यर्थः। यमादिगुणयुक्तस्य मनसः स्थितिरात्मनि धारणेत्युच्यते सद्भिर्योगशास्त्रविशारदैः। यमादिगुणयुक्तस्य मनसः आत्मनि स्थितिः धारणा। अनेन धारणा उक्ता। अग्रे धारणायाः फलमाह, प्रयोजनमाह। भवदङ्घ्रिचिन्तकाः, भवतः अङ्घ्री पादौ, तयोः चिन्तकाः सदा भवच्चरणारविन्दस्मरणनिरताः सन्तः, परमभागवताः सन्तः वयम्। भवदङ्घ्रिचिन्तकाः तेन धारणाभ्यासेन, धारणा परिशीलनेन, धारणाकलनेन भक्तिरसं, भक्तिरेव रसः, तं रसनीयत्वात् रसपदवाच्यः, भक्त्यानन्दं, भक्तिरसम्। अतएव अन्तः हृदये आर्द्रतां च, भक्तिरसम् आर्द्रतां च। आर्द्रस्य भावः आर्द्रता, सजलत्वं, सिक्तताम् अथवा विलीनताम्। भक्तिरसेन जायमानं हृदयार्द्रीभावम्। भक्तिः चित्तार्द्रत्वं जनयति इति द्वितीये दशके वयं पठितवन्तः। त्वत्पदप्रेमप्रौढिरसार्द्रता भक्तिः मे द्रुततरमस्तु इति कविः प्रार्थितवान् ननु। भक्तिरसं चित्तार्द्रतां च, चकारः श्लोके नास्ति, अध्याहर्तव्यः। भक्तिरसम् आर्द्रतां च उद्वहेम, उद्वहेम, आप्नुयाम, प्राप्नुयाम। उत् पूर्वात् वहेः विधिलिङि परस्मैपदे उत्तमपुरुषबहुवचनं। प्राप्नुयाम, वहेयं, वहेम, वहेयं, वहेव, वहेम। भगवत्स्वरूपे बुद्धेः स्थापन धारणा। तु भवदङ्घ्रिचिन्तकाः वयं तेन धारणाभ्यासेन भक्तिरसम् अन्तः आर्द्रतां च उद्वहेम, प्राप्नुयाम। द्वितीये स्कन्धे प्रथमे अध्याये मनः कर्मभिराक्षिप्तं शुभार्थे धारये धिया इति अस्ति। अर्थात् वासनाभिः मनः चञ्चलं भवति। तादृशं मनः धिया, बुद्ध्या शुभार्थे, परिशुद्धवस्तुनि भगवद्रूपे धारयेत्। पुनः एकादशे स्कन्धेऽपि भगवतः उपदेशः अस्ति।
तत् सर्वव्यापकं चित्तम् आकृष्य एकत्र धारयेत्। सर्वव्यापकं तत् चित्तम् आकृष्य एकत्र धारयेत् इति। विष्णुपुराणे अपि उच्यते, प्राणायामेन पवनं प्रत्याहारेण च इन्द्रियं वशीकृत्य ततः कुर्यात् चित्तस्थानं शुभाश्रये मूर्तं भगवतो रूपं सर्वोपाश्रय निःस्पृहं एषा वै धारणा ज्ञेया यच्चित्तं तत्र धार्यते इति। अस्तु, एवं प्रत्याहारावस्थां प्रपन्नाः वयं भगवतः विष्णोः चाक्षुष साक्षात्कार अभावेन स्फुटप्रतीतिरहिते लीलाविग्रहे अवधानेन प्रयत्नतः पुनः पुनः मुहुर्मुहुः बुद्धिं धारणां सम्यक् स्थापयेम। भवदङ्घ्रिचिन्तकाः सन्तः तेन धारणाभ्यासेन भक्तिरसं तथा हृदये आर्द्रतां च आप्नुयामः इति सारः। अस्फुटे वपुषि ते प्रयत्नतो धारयेम धिषणां मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रतामुद्वहेम भवदङ्घ्रिचिन्तकाः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।